गुरुभ्यश्च नमो भागवतीमहे गुरुणीमहे जगत्यादौ दंपतीं जगतां पुनीं विशेषभूतेन मया स्वीयैः सर्वपरिच्छदैः विदातुं प्रीतमात्मानं देवः प्रक्रमते स्वयं वासनमन्त्रस्य वेरुपश्चर्षि अतरं छन्दः कूर्महादेवता आसने विनियोगः इति आसनम् अभ्यर्च्य ओम अखिलजगदाधाररूपिणे अनन्तपद्मनाभाय कूर्मरूपाय नमः। प्रणवस्य परब्रह्मा श्री देवी गायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः। ओम भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य देवदेवताराज्याः पारिषद्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ग्रीवं स्वरामि। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः श्रीविजयो भूतिः भवानी धर्मधर्ममा भाजनं मित्र जायते नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाम् अमङ्गलं येषां प्रयुक्तो भगवान् मङ्गलायतनो हरिः नमस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषां देवरस्यामो हृदयस्थो जनार्दनः पदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। लक्ष्मीनारायणाभ्यां नमः सीतारामाभ्यां नमः। श्रीभुवनमेलुमङ्गा पद्मावती नायिका समेत श्रीनिवास परब्रह्मणे नमः। ओम श्री आदिलक्ष्मी चंचुलक्ष्मी समेत श्री लक्ष्मी नारसिंह स्वामिने नमः। सनादि पंचायत देवताभ्यो नमः। श्रीमदनंत गरुड विश्वक्सेनादि भक्त परिवारेभ्यो नमः। श्री चान्कुश बनका यतिवरादि महाभागवतेभ्यो नमः। अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्परमेष्ठिगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमो नमः इति नमस्कारं कुर्यात्। ओम तत्सत्। श्री गोविंद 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 अश श्री भगवतो श्री महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे शताब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णाकावेर्योर्मध्यदेशे भगवद्भागवताचार्याणां सन्निधौ अस्मिन् प्रवर्तमानः क्षेत्रसमीपे श्रीभू अलमेलुमङ्गा पद्मावती नायिका समेत श्रीनिवासस्वामी दिव्यसन्निधौ अस्मिन् प्रवर्तमानस्य व्यावहारिक चान्द्रमाणेन श्री प्रभवादि षष्ठी संवत्सराणां मध्ये श्रीमङ्गलकर क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे आषाढमासे पक्षे शुक्लपक्षे तिथौ षष्ठ्यां शुभतिथौ वासरः वासरस्तु भृगुवासरयुक्तायां नक्षत्रे उत्तरा नक्षत्रे शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीर्भगवतो देवदेवोत्तमश्च श्रीमान् श्रीमतः गोत्रोद्भवस्य भार्गव गोत्रोद्भवस्य नारायणाचार्य शर्मणः धर्मपत्नी लक्ष्मीनाम्याः कुमारस्य सुदर्शननामधेयस्य అందరూ ఏదో ఒక్క మనిషి అంత దగ్గర సంకల్పం తీసుకోండి. తీసుకుంటాం అవన్నీ తీసుకుంటాం. నాకు అందరూ కావాలి.